नमः। ॐ यम् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मनसदा शिवो व्यक्ताव्यक्तगुणेतरं परतरं सिद्धिभिषत्वात्मकं तस्मादुत्तमतत्त्वमक्षरमिदं ध्येयं सदा योगिभिः। ओङ्कारादितमस्तमुदलिनकं सूक्ष्मादिसूक्ष्मं परं शान्तं पञ्चमीश्वरस्वदं भव्यधितेजोमयम्। ॐ नमो भगवते रुद्राय। यं ॐ ऊर्ध्वमुखाय नमः। पूर्वे पशुपतिः पातु दक्षिणे पातु शङ्करः पश्चिमे पातु विश्वेशो नीलकण्ठसदोत्तरे ऐशान्यां पातु मे शर्वो व्याग्नेयां पार्वतीपतिः नैऋत्यां पातु मे रुद्रो वायव्यां निरोहितः नमः। अङ्गुष्ठाभ्यां नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। तर्जनीभ्यां नमः। अघोरेभ्यो सघोरेभ्यो घोरघोरेभ्यः सर्वेभ्यो सर्वेभ्यो नमस्ते रुद्रूपेभ्यः मध्यमाभ्यां नमः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। अनामिकाभ्यां नमः। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा।